आरम्भं कुर्मः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। अस्तु, इदानीं कियत्पर्यन्तम् अभवत्? 63 कारिका भवति। एतदभवत् वा? सामान्यमाश्रितं यद्यत् उपमान उपमेयोः तस्य तस्य उपमानेषु धर्मोऽन्यो व्यतिरिच्यते। एषा कारिका जाता इति मन्ये। अस्तु, विषयः स एव, किञ्चित् स एव विषयः अग्रे गच्छति। अहं पुनरेकवारं पुनस्मारयामि। कस्मात् श्लोकादारभ्य 50 कतः कुतः आरभते? मम इंटरनेट मध्ये काचित् समस्या जाता। अस्तु, 58 तः 69 पर्यन्तम् इति सन्दर्भम् एकवारं सूचयामि। संरूपम् इति अर्थात् तत्र यदा वयम् उच्चारितस्य शब्दस्य तत् कथं तस्य अन्वयः भवति, कथं तस्य बोधकत्वं भवति, तदेव संरूपम् इत्यस्य तत्र व्याख्या चलति। तदेव विषयः तत्र अग्निर्ढक् इति सूत्रे अग्निशब्दस्य विषयतः आरभ्य अस्माकं चर्चा चलति। तर्हि 58 तः 69 पर्यन्तं समानः विषयः तत्र तत्र इदानीं 63 इति कारिका अस्माकम् इदानीं समाप्ता। तर्हि इदानीं 64 इति कारिका अस्माभिः करणीया अस्ति। 64तमा कारिका। तत्र वस्तुतः पूर्वतनकारिकायाः एव किञ्चित् तस्यैव विवरणं किञ्चित् अधिकम् अत्र करोति। अहं पूर्वमेव उक्तवान्, एकं विषयं वयम् उक्तवन्तः, यदा ब्राह्मणवद् अधीते क्षत्रियः इत्यत्र ब्राह्मणस्य अध्ययनम् अनन्तरं ब्राह्मणावद् अधीते इत्यत्र ब्राह्मणाध्ययनस्य क्षत्रियाध्ययनस्य श्रेष्ठता इति वाचिकम् उक्तं, परन्तु तेन सह ब्राह्मणस्य अध्ययनम् अनन्तरं ब्राह्मणाध्ययनस्य श्रेष्ठता च अनुक्त्वा एव तत् ज्ञायते इति वयं पूर्व तत्र श्लोके दृष्टवन्तः। अर्थात् ब्राह्मणस्य अध्ययनम् अनन्तरं ब्राह्मणाध्ययनस्य श्रेष्ठता च अनुच्चारितमस्ति चेदपि बोधप्रक्रियायां सोऽपि भवति। ब्राह्मणवद् अधीते क्षत्रियः, ब्राह्मणाध्ययनतुल्यं क्षत्रियस्य अध्ययनम् इति तत्र विषयः आगतः। तर्हि तत्र ब्राह्मणाध्ययनस्य उल्लेखः नास्ति। ब्राह्मणवद् अधीयते क्षत्रियः इति अस्ति, अर्थात् क्षत्रियस्य अध्ययनस्य श्रेष्ठता, परन्तु तेन सह अनुच्चारितस्य ब्राह्मणाध्ययनस्य अनन्तरं ब्राह्मणाध्ययनस्य श्रेष्ठतायाः च बोधविषयः तत्र भवति इति कृत्वा अनुच्चारितस्यापि बोधः भवति इति पूर्वम् उक्तम् आसीत्। तमेव विषयम् अग्रे
इतोपि प्रतिपादयति आचार्यः तत्र अनुच्चारितः विषयः अपि बोधस्य विषयः भवति इति कारणं तत्र विषयः आसीत् अग्नेर्ढक् इत्यादि सूत्रेषु अग्न्यादि शब्दानाम् उच्चारणं सूत्रे अस्ति लक्ष्यस्थ शब्दानाम् उच्चारणं सूत्रे न भवति लक्ष्यस्थ विषयस्य बोधनं सूत्रस्थ शब्देन भवति तर्हि सूत्रस्थ अग्न्यादि शब्दाः उच्चारिताः लक्ष्यस्थ अग्न्यादि शब्दाः अनुच्चारिताः तर्हि कथम् अनुच्चारितेभ्यः शब्देभ्यः शब्द अनुच्चारितानां शब्दानां कार्यभाक्त्वं भवति इति प्रश्नः आसीत् विषयः सः आसीत् उच्चारितः शब्दः सूत्रस्थ शब्दः कार्यभाक् कः भवति अनुच्चारित लक्ष्यस्थ शब्दे कार्यं भवति लक्ष्यस्थ कार्यं नाम अग्निशब्दात् ठक् प्रत्ययः भवति सूत्रस्थ अग्निशब्दात् न भवति इति स्पष्टं सूत्रस्थ अग्निशब्दः केवलं लक्ष्यस्थ अग्निशब्दं बोधयति तर्हि लक्ष्यस्थ अग्निशब्दः अनुच्चारितः अस्ति तर्हि अनुच्चारितात् अग्न्यादिशब्देभ्यः कथं प्रत्ययः भवति इति पूर्वं प्रश्नः उत्पन्नः तर्हि अस्माकं तस्य उत्तरमेकम् उक्तम् अनुच्चारितस्यापि बोधविषयकत्वम् अस्ति अनुच्चारितस्य विषयस्यापि बुद्धौ भवति तत्र कार्यभाक्त्वं भवितुमर्हति इति पूर्वतनकारिकया विवृतं स एव विषयः पुनः यथा वा इति अपरेण उदाहरणेन सह तत्र गुणविषयं स्वीकृत्य इतोपि आचार्यः प्रतिपादयति अनया कारिकया तदेव अत्र अवतारिका यथा वा इति उक्तं यथा वा इत्युक्ते पूर्वोक्तविषयः एव अग्रे अनुसरति पूर्वोक्तविषयः एव अनुसरति तत्र एकनिमेषः हाँ तर्हि अनुच्चारितस्य विषयस्य कथं बोधकत्वम् इति तत्र विषयः आगतः तर्हि तस्मिन् विषये पुनः आचार्यः अग्रे प्रतिपादयति अग्रिमः विषय अग्रिमः श्लोकः वयं श्लोकं पठित्वा अग्रे गच्छामः श्लोकं पठामः गुणप्रकर्षहेतुर्यः गुणप्रकर्षहेतुर्यः स्वातन्त्र्येणोपदिश्यते तस्याश्रितात् गुणादेव प्रकृष्टत्वं प्रतीयते एकवारं गुणप्रकर्षहेतुर्यः गुणः प्रकर्षहेतुर्यः स्वातन्त्र्येणोपदिश्यते तस्याश्रितात् गुणादेव प्रकृष्टत्वं प्रतीयते एवमस्ति तर्हि तत्र गुणः प्रकर्षहेतुः यः स्वातन्त्र्येण उपदिश्यते तस्य आश्रितात् गुणाद् एव प्रकृष्टत्वं प्रतीयते इति पदच्छेदः गुणः प्रकर्षहेतुः यः स्वातन्त्र्येण उपदिश्यते तस्य आश्रितात् गुणात् एव प्रकृष्टत्वं प्रतीयते इति
तत्र पदच्छेदः। तत्र पश्यतु, इदानीम् अन्वयं पश्यामः। यः गुणः अस्ति, गुणः नाम विशेषणं। तत्र यदा शुक्लः, नीलं, पीतम् इत्यादि गुणाः, यदा तादृशगुणाः वदन्ति खलु, यदा विशेषणरूपेण वयं प्रयोगं कुर्मः गुणाः भवन्ति। तर्हि यः गुणः अस्ति इति तत्र नास्ति, अस्माभिः योजनीयं। गुणः, यः गुणः अस्ति इत्युक्ते, यः गुणः अस्ति इत्युक्ते यदा शुक्लः, नीलं, पीतम् इत्यादि यः वर्णः, गुणः नाम वर्णः इति, अत्र वर्णः इति अर्थः स्वीकरणीयः। सः द्रव्यस्य, यः गुणः अस्ति सः गुणः द्रव्यस्य प्रकर्षहेतुः भवति इति तस्य प्रथम भागस्य अर्थः। यः गुणः अस्ति, शुक्लत्व, नीलत्व, पीतत्वादि गुणः, शुक्ल, नील, पीत इत्यादि गुणः, सः गुणः यः गुणः अस्ति सः गुणः द्रव्यस्य प्रकर्षहेतुः भवति। तस्य किं वदामः, प्रकर्ष अप्रकर्षस्य हेतुः भवति। अर्थात् तस्य तद् इदानीं वयं अच्छा तस्य वर्णः एवं भवति, नीलवर्णः, बहु सुन्दरम्, अर्थात् तस्य इतोपि प्रकर्षः भवति, उत्कर्षः भवति। अर्थात् किं वदामः, तस्य उत्कर्षः नाम इतोपि तस्य महत्त्वं वर्धते, तस्य आकर्षकत्वं वर्धते इति, किञ्चित् चमत्कारत्वं वर्धते इत्यर्थः। तदेव वस्तुतः वयं वदामः, यदा अस्माकम् इष्टवर्णः भवति अथवा तत्र वर्णेन वयं किञ्चित् आनन्दिताः भवेम, तदेव यः गुणः अस्ति सः द्रव्यस्य प्रकर्षहेतुः भवति, उत्कर्षहेतुः भवति, उत्कर्षस्य कारणं भवति इत्यर्थः। तदेव प्रथमभागः। यदा शुक्लः पटः, नीलः पटः इत्यादि तत्र स्वतः पटरूपद्रव्यस्य न प्रकर्षाप्रकर्षौ, किन्तु गुणप्रकर्षादेव यः प्रकर्षहेतुः, द्रव्यप्रकर्षहेतुः गुणः शुक्लादिः इति तत्र व्याख्यायाम् अस्ति। पश्यतु, शुक्लतरः पटः इत्यत्र किमस्ति, अत्र विवरणं पश्यतु। शुक्लतरः पटः इत्यत्र किं भवति, स्वतः पटरूपद्रव्यस्य न प्रकर्षाप्रकर्षः, तस्य कोऽपि वर्णः तदा स्वयं नास्ति। तर्हि तत्र एक गुणप्रकर्षादेव तत्र कश्चन द्रव्यस्य गुणप्रकर्षहेतुः भवति तत्र वर्णः, गुणः। तद्यथा स्वातन्त्र्येण, तद्यथा इति नास्ति तत्र अस्माभिः अग्रे करणीयं भवति, योजनीयं भवति। तद्यथा स्वातन्त्र्येण, तत् स्वतन्त्ररूपेण सः गुणः स्वातन्त्र्येण किं भवति, उपदिश्यते, द्रव्यम् इव उपदिश्यते, प्राधान्येन उपविश्यते। यदा तत्र द्रव्यमिव गुणस्यापि विवरणं यदा उपदेशः भवति तदानीं तस्य आश्रितात् गुणात् प्रकृष्टत्वं प्रतीयते इति अन्वयः। कथं भवति, पुनरपि एकवारं वदामि। तद्यथा इति ब्राकेट् मध्ये ददातु, स्वातन्त्र्येण, तद् श्लोके अस्ति, द्रव्यम् इव इति नास्ति, तद् ब्राकेट् मध्ये देयम्, आवरणे ददातु कंसे, स्वातन्त्र्येण उपदिश्यते। इदानीं तदनन्तरं तदानीं तदपि श्लोके नास्ति, तदानीम् अनन्तरं तस्य आश्रितात् गुणात् प्रकृष्टत्वं प्रतीयते। इदानीं वयं विवरणं पश्यामः। इदानीम् अन्वयः जातः। यः गुणः, एकवारं पुनः अन्वयं पश्यतु, यः गुणः अस्ति सः द्रव्यस्य प्रकर्षहेतुः भवति। तद्यथा स्वातन्त्र्येण द्रव्यम् इव उपदिश्यते, तदानीं तस्य आश्रितात् गुणात् प्रकृष्टत्वं प्रतीयते। पश्यतु, द्रव्याणां स्वतन्त्र प्रकर्षः नास्ति,
उत्कर्ष अपकर्ष प्रकर्ष अप्रकर्षः इति स्वतन्त्ररूपेण तु नास्ति। तेषां प्रकर्षः गुणेन ज्ञायते। इत्युक्ते पदार्थानां गन्धः, वर्णः अथवा तादृश तथा तस्य किं भवति न्यून अधिक इत्यादि। यदा चन्दनम् अस्ति, चन्दनमिति द्रव्यस्य कः एतदस्ति, प्रकर्ष अप्रकर्षः अस्ति। तस्य गन्धस्य प्रकर्षः अप्रकर्षः भवति न, तस्य गन्धेन प्रकर्षः भवति तस्य वस्तुनः, अन्यथा तत् केवलं द्रव्यम्। एवमेवं वर्णः, यदा मयूराणां पिञ्चः, मयूराणां तस्य वर्णः, तस्य वर्णेन तस्य महत्त्वं, केवल पिञ्चः इति किं महत्त्वमस्ति, केवल द्रव्यस्य किं महत्त्वमस्ति, तस्य गुणेन तस्य प्रकर्षत्वं वर्धते। तर्हि द्रव्याणां पदार्थानां गन्धः वा भवतु, वर्णः वा भवतु, एतादृश सर्वं गुणाधारितः भवति। तत्र यदा अपरं पश्यतु भवन्तः, यदा एकं वस्त्रं, तद् शुभ्रं वस्त्रं मलिनं वस्त्रम् इति पश्यामः, शब्दद्वयम् उक्तं, वस्त्रम् इति समानमस्ति, परन्तु वयं तेन सह विशेषणं किं कुर्मः, शुभ्रं वस्त्रं मलिनं वस्त्रम् इति तत्र वयं कुर्मः चेत् कश्चन त्याज्यग्राह्यभावः मनसि उदेति। शुभ्रं वस्त्रं गृहीतुं योग्यं, मलिनं वस्त्रं त्याज्यं, तद् द्रष्टव्यं नास्ति, तद् मलिनमस्ति, तद् मलिनं वस्त्रमस्ति इति वदति चेत् वयं हस्तं न स्थापयामः। यदा तद् शुभ्रं वस्त्रमस्ति इति वयं वदामः चेत् वयं हस्तं स्थापयामः। तर्हि वस्त्रम् इति पदार्थापेक्षया तत्र तेन सह उपयुक्तः यत् विशेषणं भवति, गुणः भवति, तेन तस्य द्रव्यस्य प्रकर्षः वर्धते इति मम कथनस्य आशयः। पश्यतु, तेन गुणेन त्याज्यग्राह्यभावः भवति मनसि, त्याज्यग्राह्यभावः मनसि भवति। शुभ्रं वस्त्रमिति वयं स्वीकर्तुं सिद्धाः भवेम, मलिनं वस्त्रमिति वदति चेत् वयं स्वीकर्तुं सिद्धाः न भवेम। तर्हि क्लियर् अस्ति, गुणः द्रव्यस्य प्रकर्षहेतुः भवति। एतद् उदाहरणेन स्पष्टम्। अर्थात् इदानीं तस्मिन् विषये तु चिन्ता एव नास्ति। गुणः द्रव्यस्य प्रकर्षहेतुः अस्ति एव। पुनः गुणाः विशेषणानि, सर्वदा गुणानां किं कार्यं, तद् विशेषणमस्ति, इतरव्यावर्तकत्वं तस्य कार्यं। यदा शुक्ला गौः इत्युक्ते तद् अन्यवर्णेभ्यः गौभ्यः एतत् पृथक् इति तत्र दर्शयितुं विशेषणं। तस्य विशेषणानाम् एकस्य अपरस्माद् भिन्नं दर्शयति, एकम् अपरस्माद् भिन्नं दर्शयितुं तस्य उद्देशः विशेषणस्य। यदा वयं वदामः शुक्ल, यदा तत् गुण जाति क्रिया यदृच्छा इति भिन्न भिन्न विशेषणानि भवन्ति। गुणेन विशेषणं कर्तुं शक्यते, यदृच्छया विशेषणं कर्तुं, यदा नामकरणं कुर्मः वयम्, इदानीम् एकस्य नाम गोविन्दः, अपरस्य नाम कृष्णः, अपरस्य नाम राजा इति किमर्थं करोति, तस्मात् यदृच्छा शब्दात् एकस्य अपरस्माद् अपरेभ्यः तस्य पृथक्त्वम् अपरं करोति एकगणम्। यदा वयं पठितवन्तः यतश्च निर्धारणम् इति, वयं सप्तमी प्रकरणे कारकप्रकरणे वयं पठितवन्तः, यतश्च निर्धारणम् इति सूत्रं भवन्तः स्मरेत्। जाति गुण क्रिया इत्यादि विषयेन पृथक् भवति। तत्र एतत् सर्वं वस्तुतः विशेषणानाम् उद्देशः नाम एकस्य अपरस्मात् पृथक् दर्शयितुं विशेषणानां कार्यम्। एते सर्वे द्रव्याश्रिताः एते गुणाः, परन्तु कुत्रचित् एते गुणाः द्रव्यमिव तस्य प्रयोगः भवति। कुत्रचित् द्रव्यमिव तेषां प्रयोगः भवति, द्रव्यमिव प्रयोगः भवति। यदा एव उदाहरणं वदामः चेत् तत्र शुक्लतरः पटः इति उदाहरणं। शुक्लतरः पटः, तत्र गुणमस्ति, शुक्लतरत्वम् इति गुणः अस्ति। शुक्लतरं रूपम् अस्य
इति शुक्लतरः पटः इति एकं वाक्यम् अपरं वाक्यमस्ति शुक्लतरं रूपम् अस्य इति वाक्यं शुक्लतरं रूपम् अस्य इति वाक्यं तत्र पश्यतु द्रव्यस्य प्रयोगः एव नास्ति शुक्लतरं रूपम् अस्य इति प्रयोगे किं नास्ति द्रव्यस्य प्रयोगः एव नास्ति केवलं गुणस्य प्रयोगः तत्र द्रव्यं कुत्र अस्ति द्रव्यस्य प्रयोगः नास्ति केवलं गुणः तत्र पुनः वदामि शुक्लतरः पटः तत्र तस्य गुणः शुक्लतरं रूपम् अस्य इति दृष्टान्ते द्रव्यरूपेण तस्य प्रयोगः भवति अर्थात् एकः तत्र एतद् अपेक्षया इतोपि शुक्लवर्णः अधिकः अस्ति तत्र इत्यर्थः शुक्लः पटः शुक्लतरः एषः इति यत्र भवति तत्र अधिकत्वं यदा दर्शयति मनोहरत्वं दर्शयितुं तत्र मनोहरं मनोहरतरं मनोहरतमम् इत्यादि प्रकर्षपरम्परा एव अस्ति गुणानां प्रकर्षपरम्परा एव अस्ति मनोहरं मनोहरतरम् एतद् मनोहरतमम् अस्ति इत्यादि प्रयोगाः केवलं गुणानेव दर्शयन्ति तत्र द्रव्यं नास्ति तर्हि कुत्रचित् किं भवति केवलविशेषणानामपि प्रयोगः भवति केवलगुणानामेव प्रयोगः भवति इति आचार्यः अत्र दर्शयति अर्थात् अत्र सर्वत्र अनुच्चारिते द्रव्ये किं भवति एषा प्रकर्षपरम्परा कुत्र अन्वेति अनुच्चारिते द्रव्ये अयं शुक्लतरः इत्युक्तं तत्र द्रव्यं नास्ति तथापि अनुच्चारिते द्रव्ये शुक्लतरः इति गुणस्य किं भवति सम्बन्धः भवति तत्र द्रव्यम् अनुच्चारितं गुणः उच्चारितः द्रव्यम् अनुच्चारितं गुणः उच्चारितः तर्हि अनुच्चारिते द्रव्ये उच्चारितः गुणः अन्वेति अथवा सम्बध्यते तेन किं कथयितुमिच्छति आचार्यः तत्र तस्य आशयः नाम तत्र एवं सर्वदा उच्चारितस्यैव बोधकत्वमस्ति इति तथा नास्ति अनुच्चारितस्यापि किं भवितुमर्हति तत्र किं बोधकत्वं भवितुमर्हति कार्यभाक्त्वं भवितुमर्हति इति आचार्यः एतेन उदाहरणेन कथयितुमिच्छति तस्मादेव तत्र अस्माकम् उदाहरणे सूत्रादिषु अग्न्यादिशब्दाः उक्ताः लक्ष्यस्थ अनुच्चारितस्य शब्दानां कथं सूत्रस्थ शब्दैः ग्रहणं भवति इति प्रश्नः अस्ति तर्हि वयम् एतदेव सिद्धान्तयितुम् इच्छामः कुत्रचित् अनुच्चारितस्यापि शब्दस्य द्रव्यस्य शब्दस्य कार्यभाक्त्वं भवति इति आचार्यः अनेन प्रतिपादयितुम् इच्छति यदा अपरमपि एकं पश्यामः कश्चन वदति एकः उक्तवान् केवलं कियत् सुन्दरमस्ति इति अहं वदामि कियत् सुन्दरमस्ति अथवा उत्तमः वर्णः इति अहम् उक्तवान् उत्तमः वर्णः इति कोऽपि उच्चरति एतत् श्रुत्वा अपरः किं चिन्तयति अपरस्य मनसि किं भवति कस्यचित् द्रव्यस्यैव बोधः भवति खलु कस्यचित् द्रव्यस्यैव भवति उत्तमः वर्णः इति चिन्तयति चेत् वर्णः गुणः वर्णः केनापि द्रव्येण सह एव भवति स्वयं वर्णः न भवति द्रव्येण सह एव भवति तर्हि कोऽपि वदति उत्तमः वर्णः यः शृणोति तस्य मनसि उत्तमवर्णयुक्तद्रव्यस्यैव बोधः भवति केवलं वर्णस्य न भवति द्रव्यस्यैव बोधः भवति द्रव्यम् उच्चारितं वा अत्र उच्चारितं नास्ति उच्चारितं केवलं गुणः द्रव्यं न उच्चारितं तर्हि अनुच्चारितस्य द्रव्यस्य बोधः भवति खलु एतदेव वस्तुतः पश्यामः फिलासफी आफ् दि सौण्ड् इति यद् वदामः एतदेव अस्ति तत्र शब्दः अनुच्चारितः अहं केवलम् एतदेव वदामि किम् अरे उत्तमः वर्णः तर्हि भवन्तः चिन्तयन्ति उत्तमवर्णयुक्तद्रव्यस्यैव बोधः भवति
द्रव्यम् उच्चारितं वा न उच्चारितम् अहं केवलं गुणस्य एव उच्चारणं कृतवान् परन्तु द्रव्यस्य बोधः भवति कस्यचित् पदार्थस्य बोधः भवति तर्हि अनुच्चारितस्य पदार्थस्य बोधः भवति खलु तत्र कथं भवति तत् तदेव वदति अनुच्चारितस्यापि शब्दस्य कार्यभाक्त्वं भवति इति आचार्यः एतेन उदाहरणेन एतद् मानसिकी प्रक्रिया पूर्णरूपेण सैकलाजिकल् अस्ति मानसिकी प्रक्रिया अस्ति एषा तद् भवति तद् तथा बोधः भवति भवन्तः तद् नास्ति इति वक्तुं न शक्नुवन्ति तेन कारणेन तत्र एवमेव अनुच्चारितस्य लक्ष्यस्थ अग्निशब्दस्यापि कार्यभाक्त्वं भवति इति आचार्यस्य आशयः उच्चारितस्य सूत्रस्थशब्देन उच्चारित सूत्रस्थ अग्न्यादिशब्देन अनुच्चारित लक्ष्यस्थ अग्न्यादिशब्दानां कार्यभाक्त्वं भवति ततः इति एषः एतया कारिकया आचार्यः अत्र प्रतिपादयति तत्र पुनरपि अन्वयम् एकवारं क्रमशः पश्यामः पुनरपि एकवारं पश्यामः यः गुणः अस्ति सः द्रव्यस्य प्रकर्षहेतुः भवति इति उक्तं सः द्रव्यस्य प्रकर्षहेतुः भवति इति उक्तं तद् यथा पुनः स्वातन्त्र्येण द्रव्यमिव उपदिश्यते तद् यथा पुनः पुनः सः गुणः स्वातन्त्र्येण स्वतन्त्रतया द्रव्यं विना स्वातन्त्र्येण इत्युक्ते स्वतन्त्ररूपेण द्रव्येण विना गुणस्य द्रव्यमिव स्वातन्त्र्येण द्रव्यम् इव उपदिश्यते द्रव्यमिव उपदिश्यते गुणस्य उपयोगः द्रव्यमिव भवति तदानीं तस्मिन् समये तस्य आश्रितात् अर्थात् स्वतन्त्ररूपेण आश्रितात् तस्मात् गुणात् स्वतन्त्ररूपेण प्रयुक्तात् तस्मात् गुणात् किं भवति प्रकृष्टत्वं प्रतीयते वस्तुनः अथवा द्रव्यादीनां तत्र प्रकृष्टत्वं शुक्लादिगुणानां श्रेष्ठता प्रतीयते इत्युक्ते भासते इत्यर्थः प्रकृष्टत्वं प्रकर्षः प्रतीयते गुणात् शुक्लत्वरूपात् धर्मात् एव प्रकृष्टत्वं प्रतीयते द्रव्यस्य उच्चारणस्य आवश्यकता नास्ति तद्विना अपि केवल गुणोच्चारणेन द्रव्यस्य प्रकृष्टत्वं यथा प्रतीयते तद्वत् अत्रापि अनुच्चारितस्य लक्ष्यस्थ शब्दस्य कार्यभाक्त्वम् इति तस्य आशयः तद् कथम् अन्वयः इति वदामि सूत्रस्थशब्दः गुणः इव अस्ति अर्थात् विशेषणमिव अस्ति लक्ष्यस्थशब्दः द्रव्यमिव अस्ति एवं कनेक्ट् करणीयम् यदा वयम् एकं टेबल् कुर्मः तर्हि टेबल् मध्ये अहम् अत्र दर्शयितुं मम हस्ते इदानीं किमपि नास्ति यदा विद्यालये अस्ति चेत् अहं बोर्ड् द्वारा दर्शयितुं शक्नुमः तत्र पश्यतु विशेषणं शब्दः सूत्रस्थशब्दः विशेषणं लक्ष्यस्थशब्दः विशेष्यम् अत्रापि गुणः किमिव अस्ति विशेषणं द्रव्यं विशेष्यम् तर्हि अत्र केवल गुणोच्चारणेन अनुच्चारितस्य द्रव्यस्य ग्रहणं भवति कार्यभाक्त्वं भवति अत्रापि अनुच्चारितेन शब्देन लक्ष्यस्थ शब्दस्य कार्यभाक्त्वं भवति इति तथा टेबल करणीयम् 1 2 1 2 इति करणीयम् 1 विशेषणं सूत्रस्थ शब्दः विशेष्यं लक्ष्य आग्नेय इत्यत्रत्य शब्दः यदि वयं लौकिक उदाहरणे विशेषणम् अथवा गुणः इति एकत्र अपरत्र विशेष्यं द्रव्यं तस्य केवल गुणोच्चारणेन द्रव्यस्यापि बोधः भवति एवमेवम् अत्रापि विशेषणेन सूत्रस्थ शब्दस्य उच्चारणेन विशेष्यस्य लक्ष्यस्य शब्दस्य कार्यभाक्त्वं भवति इति तथा तस्य समन्वयः करणीयः तदा तस्य करेक्ट् समन्वयः भवति गुणः द्रव्यं विशेषणं विशेष्यम् अत्र एवं कनेक्ट् करणीयं भवति तर्हि तस्य आशयः भवति अहम् इदानीं मम तावत् एक्स्पर्टैस् नास्ति कंप्यूटर् मध्ये तथा एवं दर्शयितुम् अहं तथा एतत् सर्वं कर्तुं मम समयः अपि नास्ति
वस्तुतः अस्तु एषः विषयः यदि स्पष्टः जातः चेत् वयम् अग्रे गच्छामः। तर्हि अहम् अन्वयम् उक्तवान्, इदानीम् एकवारं श्लोकं पठित्वा वयम् अग्रे गच्छामः। गुणाप्रकर्षहेतुर्यः गुणाप्रकर्षहेतुर्यः स्वातन्त्र्येणोपदिश्यते स्वातन्त्र्येणोपदिश्यते तस्याश्रिताद् गुणादेव तस्याश्रितादेव प्रकृष्टत्वं प्रतीयते। प्रकृष्टत्वं प्रतीयते। योग्यम्। अग्रिमः श्लोकः। इदानीम् एतद् गुणः अनन्तरं द्रव्यम् इति यदा उदाहरणम् उक्तम्, एवं प्रकृते अपि तस्य समन्वयं करोति आचार्यः अत्र। एवं प्रकृते अपि इत्याह। पूर्वोक्त उदाहरणं यथा इति उक्तं खलु, यथा इति आचार्यः उक्तवान्, तस्य समन्वयं करोति अत्र, तस्य समन्वयं करोति। यत्र यत्र शब्दस्य उच्चारणं करोति तत्र शब्दस्य कार्यभाक्त्वं नास्ति, उच्चारितस्य शब्दस्य कार्यभाक्त्वं नास्ति। तत् प्रतिपादयितुम् आचार्यः वदति एवं प्रकृते अपि इत्याह। तत्र श्लोकं पठामः। अग्रिमः श्लोकः। तस्याभिधेयभावेन यः शब्दः समवस्थितः तस्याप्युच्चारणे रूपम् अन्यत् तस्माद् विविच्यते। पुनरेकवारम्। तस्याभिधेयभावेन यः शब्दः समवस्थितः तस्याप्युच्चारणे रूपम् अन्यत् तस्माद् विविच्यते। तत्र तस्य अभिधेयभावेन यः शब्दः समवस्थितः तस्यापि उच्चारणे रूपम् अन्यत् तस्मात् विविच्यते इति अस्ति। तस्य अभिधेयभावेन यः शब्दः समवस्थितः तस्यापि उच्चारणे रूपम् अन्यत् तस्मात् विविच्यते इति पदच्छेदः। तस्य अभिधेयभावेन इति उक्तम्। तस्य इत्युक्ते अग्निर्ठक् इत्यादि सूत्रेषु उच्चारित अग्न्यादि शब्दस्य इत्यर्थः। अभिधेयभावेन, अभिधेयः
अभिधेयः इत्युक्ते वाच्यम् उच्चारितस्य शब्दस्य वाच्यम् तत्र पश्यतु वाच्यवाचकसम्बन्धः इति भवति वाचकः इति यद् वयम् उच्चारणं कुर्मः सः वाचकः अथवा अभिधा तस्य यः अर्थः भवति तद् वाच्यम् यदा लेखनी इति वयं वदामः लौकिक उदाहरणं वदामि लेखनी इति वाचकः लेखनी इति तस्य वाचकस्य वाच्यं नाम यद् वयं लेखितुम् उपयोगं कुर्मः तद् तस्य किं भवति तस्य वाच्यं भवति अर्थः सः अभिधेयः भवति यः कोऽपि वा शब्दः उच्चारितः भवति तस्य कश्चन अभिधेयः भवति अभिधेयः नाम वाच्यम् अभिधेयशब्दस्य वाच्यम् इत्यर्थः तस्य इत्युक्ते अग्नेर्ढक् इत्यादि सूत्रे अग्न्यादिशब्दस्य वाच्यरूपेण अथवा अभिधेयरूपेण कः भवति अभिधेयरूपेण अग्निपदार्थः तु न भवति अग्निर्ढक् इति सूत्रे यः अग्निशब्दः उच्चारितः भवति यः वाचकः तत्र अस्ति सूत्रे तस्य सूत्रे यः वाचकः भवति तस्य वाच्यं सः अग्निपदार्थः न भवति तत्र किं भवति लक्ष्यस्थ अग्निशब्दः भवति लक्ष्यस्थ आग्नेय इत्यत्रत्य अग्निशब्दः अभिधेयः कस्य अभिधेयः अग्नेर्ढक् इति सूत्रे यः शब्दः उच्चारितः यः वाचकः उच्चारितः तस्य अभिधेयः अस्य अभिधेयभावेन अथवा वाच्यरूपेण यः शब्दः समवस्थितः भवति आग्नेय इति यः शब्दः समवस्थितः भवति स्वीकृतः भवति इत्यर्थः तस्य उच्चार्यमाणस्य अग्निर्ढक् इत्यत्रत्यस्य अभिशब्दस्य अभिधेयाभावेन वाच्यत्वेन यः शब्दः आग्नेय इत्यत्र अत्रत्यः अग्निशब्दः समवस्थितः स्वीकृतः समवस्थितः भवति तस्यापि उच्चारणे पुनः उच्चारणे तत्र आग्नेय इति इदानीं 1 2 3 प्रथमम् अग्नेर्ढक् इति सूत्रे अग्नि इति वाचकः तस्य वाच्यमस्ति आग्नेय इत्यत्रत्य तद्वाच्यम् आग्नेय इत्यत्रत्य अग्नि तद् वयं स्वतन्त्ररूपेण आग्नेयशब्दस्य प्रयोगं कुर्मः इति चिन्तयतु पुनः आग्नेयशब्दस्य प्रयोगं कुर्मः चेत् सः वाचकः जातः तस्य वाच्यं भवति ओरिजिनल् अग्नि एतद् अग्निहोत्रे यद् अग्निः भवति सः अग्निः भवति तर्हि स्टेप् 1 2 3 इति भवति 1 किमस्ति सूत्रस्थ अग्निशब्दः वाचकः तस्य वाच्यं किमस्ति आग्नेय इति शब्दे यः अग्निशब्दः भवति सः तद्वाच्यम् इति फस्ट् स्टेप् देन् नेक्स्ट् स्टेप् आग्नेयशब्दस्य वयम् उच्चारणं कुर्मः पुनः तर्हि आग्नेयशब्दः वाचकः तस्य वाच्यं किं भवति तस्य वाच्यम् ओरिजिनल् किं भवति सूत्रोक्त अग्निशब्दः न भवति तद्भिन्न अग्निशब्द स्वरूपम् अग्निशब्दस्य स्वरूपस्य ग्रहणं भवति यदा वयं यागे यद् ओरिजिनल् अग्निः भवति तस्य ग्रहणं भवति अग्नेयः आग्नेय इति शब्दस्य अग्नेय इदम् इति आग्नेयम् इति तत्र आग्नेयशब्दस्य वयम् उच्चारणं कुर्मः चेत् सः वाचकः भूत्वा अग्निपदार्थस्वरूपस्य ग्रहणं बोधनं करोति तत्र भेदः जातः न इदानीं तदेव अहम् उक्तवान् 1 2 3 इति उक्तवान् प्रथमं 1 अग्निर्ढक् इति सूत्रस्य अग्निशब्दः सो इदानीं तद् वाचकः तस्य वाच्यम् अग्नेय इति लक्ष्यस्थ अग्निशब्दः सा प्रक्रिया समाप्ता इदानीम् अभवत् इदानीं नेक्स्ट् वयम् आग्नेयशब्दं स्वीकुर्मः तर्हि सः शब्दः वाचकः
तस्य वाच्यं किं भवति? तस्य वाच्यं भवति अग्निपदार्थः, ओरिजिनल अग्निपदार्थः, तत्र शब्दः न भवति। एवं प्रक्रिया भवति इति तदेव उक्तं तत्र तस्य अभिधेयभावेन यः शब्दः समवस्थितः भवति तस्यापि पुनः उच्चारणे इत्युक्ते आग्नेय शब्दस्य पुनः उच्चारणे तस्माद् अन्यद् रूपं विविच्यते, तस्माद् अन्यत् रूपं विविच्यते, तस्माद् आग्नेय शब्दाद् अन्यस्य कस्यचित् वाच्यस्य ग्रहणं भवति। अन्यस्य वाच्यस्य नाम स्पष्टं, तत्र अग्निपदार्थस्य ग्रहणं भवति इति तत्र शाब्दबोध प्रक्रिया भवति इति तस्य कथनस्य आशयः। तदेव तत्र एतस्य व्याख्यायामपि तदेव उक्तं। तत्र यदा वयम् एवं न भवति, उल्टा एतत् न भवति। यदा यदा अग्निशब्दसूत्रे अग्निशब्दः तद् वाचः, तस्य वाच्यम् अग्नेयशब्दः, तर्हि अग्नेयशब्दस्य उच्चारणेन उल्टा अग्नेर्ढक् इति सूत्रस्य अग्निशब्दस्य बोधः न भवति, तस्मात् भिन्नम् अग्निपदार्थस्य बोधः भवति इति। तदेव तस्मात् अन्यत् रूपम् इति। तस्य अन्यत् इत्यस्य कः अर्थः? अन्यत् इत्युक्ते सूत्रे आगत अग्निशब्दः न, अन्यत् किञ्चित् भवति। अन्यत् किञ्चित् भवति इत्युक्ते अग्निशब्द भिन्नस्वरूपं तत्र तस्य ग्रहणं भवति इति। एवं तत्र पुनः एवम् अभिधेयभावेन यः समवस्थितः तस्माद् अन्यद् विविच्यते। तर्हि सूत्रस्थ अग्निशब्दः लक्ष्यस्थ अग्निशब्दस्य कृते लक्ष्यस्थ अग्निशब्दः शास्त्रप्रवृत्तिनिमित्तं, यदा यागादिविषयप्रवृत्तिनिमित्तम् इति ज्ञातव्यम्। सूत्रे उच्चारितस्य तत्र अग्निशब्दस्य ठक् प्रत्ययः न भवति, लक्ष्यस्थ अग्निशब्दे ठक् प्रत्ययः भवति, सः अग्नेयशब्दः भवति। पुनः सः अग्नेयशब्दः यस्य अभिस्वीकरणयोग्यम् अग्निपदार्थस्य ग्रहणं भवति। एवं पश्यतु, लोकेपि एवं भवति। यदा वयं वदामः लोकेपि कथं भवति इति, गामानय इति वदति, लोके गामानय इति वदति। तत्र गाम् इति शब्दग्रहणे शब्दश्रवणेन सास्नालाङ्गूल ककुत घुर विषाणयुक्त पदार्थस्य ग्रहणं भवति। सो गामानय इति वदति चेत् गाम् इति शब्दं न आनयति, गामानय इति चेत् गोपिण्डमानयति, गोपिण्डमानयति इत्युक्ते स्नासनालाङ्गूल ककुत विषाणयुक्त गोपिण्डमानयति, गोशब्दं न आनयति, गोशब्दं न आनयति। एवमेव तत्रापि कार्यान्वयमपि अत्र अस्ति। यदा उभयदापि अस्ति, यदा यदा शब्दान्वयः इव यदा वयं वृद्धिः भवति इति वयं वदामः, वृद्धिः भवति इत्युक्ते वृद्धिशब्दः न भवति, वृद्धिः भवति इत्युक्ते आदैच् भवति, गुणः भवति इत्युक्ते अदेङ् भवति, न तु गुणशब्दः भवति। उभयमपि अर्थात् तत्र संरूपं शब्दस्य अशब्दसंज्ञा इति अस्ति। शास्त्रे व्याकरणशास्त्रे यदि सामान्यशब्दानां तत्र ग्रहणं भवति चेत् शब्दस्यैव तेषां शब्दानामेव ग्रहणं करणीयं। पारिभाषिकशब्दानां प्रयोगं करोति चेत् तस्य अर्थस्य ग्रहणं करणीयम् इति अस्ति। यदा गोशब्दस्य उच्चारणं करोति सूत्रे गाम् इति वा अग्नि इति उच्चारणं भवति, अग्निशब्दस्यैव ग्रहणं करणीयं। परन्तु संज्ञा वृद्धि गुणः टी इत्यादि संज्ञा ग्रहणं करोति चेत् तस्य अर्थस्य ग्रहणं करणीयम् इति अस्ति। इति तस्य प्रयोगस्य अर्थः। सामान्यं तदेव अस्ति तत्र विवरणं, तावदेव वक्तव्यमस्ति। अयं विषयः इतोपि अग्रे अनुवर्तेत, किञ्चित् विवृतविषयमेव लघुभेदः, परन्तु तदेव विवरणम् अग्रे गच्छति। तर्हि एकवारं पुनरपि वयम् एतस्य अन्वयं पश्यामः। तस्य अभिधेयभावेन
यः शब्दः समवस्थितः भवति। पश्यतु, किञ्चित् टेक्निकलि उक्तं, किमपि नास्ति, वाच्यरूपेण यः शब्दः समवस्थितः, कारणं सूत्रे उच्चारितः अपि शब्दः तस्य वाच्यमपि शब्दः। वारं वारम् अहम् अण्डर्लैन् कृत्वा वदामि, भवतां बुद्धौ तत् क्लियर् भवतु। सूत्रे उच्चारितः शब्दः वाचकः, तस्य वाच्यमपि शब्दः एव। अग्निशब्दः, आग्नेय इत्यत्रत्य लक्ष्यस्य शब्दः, सः समवस्थितः भवति। पुनः तस्यापि पुनः आग्नेयशब्दस्य पुनः उच्चारणे तस्माद् अन्यत् रूपं विविच्यते। अर्थात् पूर्वोक्त अग्निशब्दात् भिन्नं तत्र रूपं तत्र विविच्यते इति तस्य आशयः। अभिधेयभावेन यः समवस्थितः तस्माद् अन्यत् विविच्यते इति। तर्हि श्लोकस्य भवन्तः यदि कोऽपि संशयः अस्ति चेत् प्रष्टुमर्हन्ति। कस्यापि अवगतमिति मन्ये। तदेव अहं रिपीट् कुर्वन् अस्मि, कारणं श्लोके कारिकायां तदेव किञ्चित् भिन्न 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 उदाहरणैः सह तदेव प्रतिपादयति। अस्तु, तर्हि एकवारं पुनः श्लोकं पठित्वा अग्रे गच्छ। तस्याभिधेयभावेन तस्याभिधेयभावेन यः शब्दः समवस्थितः यच्छब्दः समवस्थितः तस्याप्युच्चारणे रूपम् तस्याप्युच्चारणे रूपम् अन्यत् तस्माद् विविच्यते। अन्यत् तस्मात् विविच्यते। एवं पश्यामि, वयम् अत्र तिष्ठामः इदानीं।